संस्कृत मुद्गल पुराण खंड 9 योगचरितम अध्याय 19 योगामृतार्थशास्त्रे पुराण श्रवणादि विधिवर्णनम. श्री गणेशाय नमः. सूत उवाच. शुचिः स्वधर्मनिष्ठः स एकभुक्तपरायणः ब्रह्मचर्यसमायुक्तो रात्रौ सुप्यात् तथा भुवि अनृतादिकमेवं सत्यं जेत् सर्वं समाहितः हविष्यान्नं च भूत्वा तु शृणुयादिदमुत्तमं गणेशसन्निधाने वै वने वा स्वगृहे स्थितः शृणुयान्मौद्गलं पूर्ण योगभक्तिपरायणः अथवा कामनायुक्तो निष्कामो वा भवेन्नरः शृणुयान्नियमे संस्थः स सद्यश्च फलं भवेत् यत्र वक्ता भवेद्यस्य तत्र गत्वा महामतिः शृणुयादथवा विप्र पुराणमिदमुत्तमं ब्राह्मणक्षत्रियो वापि वैश्यो वा शृणुयादिदं शूद्रश्चेद्ब्राह्मणं कञ्चित् पुरस्कृत्य समाहितः भाद्रशुक्लप्रतिपदमारभ्य च चतुर्दिनं पारायणं मौद्गलस्य श्रोतव्यं तैरुपोषितैः माघसंज्ञे तथा मासे तथा ज्येष्ठे प्रकीर्तितं पारायणं मौद्गलस्य श्रोतव्यं सर्वसिद्धये अथवा भाद्रमासस्य प्रतिपत्तः समारभेत् अश्विन्यां पूर्णिमायां तत् पुराणं च समापयेत् एवं माघे तथा ज्येष्ठे सार्धमासैकमानतः श्रोतव्यं मौद्गलं पूर्णं सर्वभावपरायणैः अथवा भाद्रमासे च प्रतिपत्तः समारभेत् पुराणं मौद्गलं विप्र श्रूयाद्वर्षतमात्रतः पुनर्भाद्रपदं प्राप्य चैकभुक्तपरायणः प्रतिपद्यां निराहारो भवेद्यावच्चतुर्थिका पञ्चम्यां मौद्गलं पूर्णं समापयतु तन्नरः एवं श्रुत्वा फलं सद्यो लभेदीप्सितमं जसा विधिं तत्र प्रवक्ष्यामि मण्डपं कारयेन्नरः तोरणादिसमायुक्तं नानाशोभासमन्वितम् आदौ गणेश्वरं तत्र पूजयेत् पुस्तकं तथा ततो मुद्गलविप्रेन्द्रं शुकं योगविशारदं पठते मौद्गलं तत्र संस्थितौ शुकमुद्गलौ ततः पौराणिकं शान्तं पूजयेद्भावसंयुतः ततः श्रोतृगृणान् पूज्य प्रार्थयेत् स्नेहसंयुतः पौराणिकं तथा पुण्यं शृणुयादिदमुत्तमम् अर्थेन संयुतः सर्वं मौद्गलं शृणुयान्नरः सर्वार्थनिपुणस्तेन सर्वसिद्धियुतो भवेत् यदा चतुर्दिनैः श्राव्यं तदार्थपरिवर्जितं पारायणं समाख्यातं सर्वसिद्धिप्रदायकं नित्यमुत्सवसंयुक्तो भवेद् धर्मपरायणः नानादारनतो भूत्वा ब्राह्मणादिश्च भोजयेत् गणेशप्रीतये सर्वं कुर्याद्धीमान्निरन्तरं विदित्वा धन्यमात्मानं शृणुयादिदमुत्तमम् अन्ते गणेश्वरं सोऽपि पुराणं पूजयेत् परैः राजोपचारकाद्यैस्तु भक्तिभावसमन्वितः ततः पौराणिकं पूज्य तोषयेत्तं धनादिभिः रत्नाद्यैर्हर्षसंयुक्तः प्रार्थयेन्नम्र
प्रार्थयेन्न म्रकन्धरः तारितोऽहं त्वया नाथ पुराणश्रावकेन वै अधुना कृतकृत्योऽहं जातस्ते पाददर्शनात् एवं प्रार्थ्यं नमस्कृत्य ततः सर्वान् समागतान् दक्षिणाद्यै समातोष्य ततस्तं विसर्जयेत् पौराणिकं ततो भूयः समानीय महायशाः श्रोतॄनन्यान् द्विजादींश्च भोजयेन्मोदकादिभिः ततस्तान् स नमस्कृत्य पारणं यः समाचरेत् एवमिप्सितकं प्राप्यहान्ते ब्रह्मोमयो भवेत् अथवा मौद्गलं विप्र शृणुयान्नित्यमादरात् यथेच्छया समायुक्तः स्वेच्छा भोजनकारकः ब्रह्मचर्यादिहीनः स भक्तिभावसमन्वितः गणेशप्रीतये हर्षात् सर्वसिद्धिं लभेत् पराम् अकिञ्चनोऽपि विप्रेश शृणुयाद् भक्तिसंयुतः यथा शक्तिविधानेन स पूजादिकमाचरेत् शमिमन्दार दुर्वादैरथवा यः समर्चयेत् फलं सर्वं लभेत् सोऽपि पूजादानाद्दिजं परं यादृशो विभास्वस्य तादृशं स चमाचरेत् तेन विघ्नेश्वरः प्रीतो भवेत् सर्वप्रदायकः श्लोकार्धं श्लोकपादं वा पदं श्लोकस्थमेव वा शृणुयान्मौद्गलस्यापि स धन्यो नात्र संशयः किं पुनः श्रद्धया युक्तः पुराणं शृणुयात् परं सम्पूर्णं तस्य विप्रेश सफलं जननं भवेत् नित्यं यः शृणुयात् भक्त्या सर्वमाप्य स विप्रप दर्शनात् सर्वजन्तूनां तारको भवति प्रभुः यथा गणेश्वरो देवस्तथासौ नात्र संशयः ब्रह्मीभूत इव प्राज्ञस्तिष्ठे द्वे भूमिमण्डले एतत्ते सर्वमाख्यातं सविधिश्रवणं परं पठनं तु पुराणस्य मौद्गलस्य समासतः ओमिति श्रीमदान्ते पुराणोपनिषदि श्रीमन्मौद्गले महापुराणे नवमे खण्डे योगचरिते योगामृतार्थशास्त्रे पुराणश्रवणादिविधिवर्णनं नाम एकोनविंशोऽध्यायः।